नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतंत्रां नवरस रुचिरां निर्मितिम् आदधति भारती कवेर्जयति। काव्य प्रकाशस्य दशमोल्लासे अर्थालंकाराः निरूपिताः सन्ति। अद्य द्वौ अलंकारौ प्रतिपादनीयौ स्तः। तत्र प्रथमः अलंकारः वर्तते अन्योन्यम्। अन्योन्य नामकः अलंकारः। द्वितीयः अलंकारः उत्तरं वर्तते। उत्तरालंकारः अस्ति। तत्र अन्योन्यालंकार विषये कथितं यत् द्वयोः पदार्थयोः एकया क्रियया जननम् उत्पत्तिः अन्योन्य नामकः अलंकारः भवति। लक्षणं वर्तते क्रियया तु परस्परं वस्तुनोः जनने अन्योन्यम्। क्रियया क्रिया द्वारा वस्तुनोः द्वयोः सिद्धयोः पदार्थयोः परस्पर जनने परस्परोत्पादने अन्योन्यम अर्थात अन्योन्य नामकः अलंकारः भवति। क्रिया द्वारा द्वयोः सिद्ध पदार्थयोः परस्पर जन्यजनक भावः यः कवि प्रतिभायाः विषयः भवति स एव अन्योन्य नामकः अलंकारः उच्यते। वृत्तौ लिख्यते अर्थयोः। कारिकायां वस्तुनोः इति पदं यत् वर्तते तस्य विवरणम् अस्ति अर्थयोः। तो अर्थयोः पुनः कारिकायां क्रियया इति पदं प्रयुक्तं। तत्र कया क्रियया इति संदेहः भवति। किम एकया क्रियया अथवा भिन्नया क्रियया? तत्र उच्यते एकक्रियामुखेन। पदार्थयोः एकक्रियामुखेन परस्परं कारणत्वे सति अन्योन्य नामा अलंकारः भवति। क्रिया द्वारा द्वयोः पदार्थयोः वर्ण्यमाना परस्पर कारणता अन्योन्य नामकः अलंकारः वर्तते। वस्तुतः द्वयोः सिद्धयोः पदार्थयोः जन्यजनक भावः न भवति। जन्यजनक भावः क्रिया द्वारा एव भवति। यथा दंडः घटं स्वभ्रमण रूपया क्रियया एव करोति, घटम उत्पादयति। तो घटम प्रति
दंडस्य या कारणता वर्तते सा भ्रमण क्रिया द्वारा वर्तते। अतएव एक क्रिया मुखेन इति मुखपदं प्रयुक्तं। टीकाकारैः तत्र प्रतिपादितं यत् सिद्धयोः पदार्थयोः कार्यकारण भावः साक्षात् न संभवति, क्रिया द्वारा एव संभवति। तत्रापि अलंकारत्वेन तदैव गणना भवति यदा तत्र एका एव क्रिया भवति, एकया एव क्रियया परस्परस्य कारणता परस्परं प्रति कारणता यत्र निरूप्यते। एवं एतादृशे स्थले अन्योन्य नामकः अलंकारः स्वीक्रियते। अत्र वस्तुतः क्रियायाः एव जननं भवति, किंतु क्रियानिष्ठा या वर्तते जन्यता अथवा क्रियानिष्ठा या वर्तते जनकता कारणता सा द्रव्येषु आरोप्य उच्यते यत् एषां द्रव्याणां जन्यजनक भावः अस्ति। उदाहरणं दीयते। गाथा, प्राकृत गाथा अस्ति। हंसानां सरेहिं सिरी, ऐसा प्राकृत गाथा वर्तते। संस्कृत छाया अस्ति। हंसानां सरोभिः श्रीः सार्यते अथ सरसां हंसैः अन्योन्यमेव एते आत्मानं केवलं गरयन्ति। एते जे सन्ति ये हंसाः सन्ति। एते ये तडागाः सन्ति, सरः पदवाच्याः ये तडागाः सन्ति, ते परस्परं गरयन्ति, गुरुं कुर्वन्ति। महत्वपूर्णं महिममण्डितम् आत्मानं कुर्वन्ति। हंसाः सरोवराणां श्रियं वर्धयन्ति। यत्र सरोवरेषु हंसाः निवसन्ति तेषां सरोवराणां श्रीः सौन्दर्यं वर्धते। सौन्दर्यं सारी क्रियते, सौन्दर्य रूपं सारं तत्र वर्धते। एवं हंसाः यदि अन्यत्र जलाशये तिष्ठन्ति तर्हि तत्र तेषां श्रीः न वर्धते। यदा ते सरोवरेषु सरःसु तिष्ठन्ति तदा तेषां श्रीः वर्धते। एवं अत्र वर्णितं यत् तडागाः हंसानां श्रियं वर्धयन्ति। एवं हंसाः तडागानां श्रियं वर्धयन्ति। एवं परस्पर श्रीसारता संपादनं सौन्दर्यसारतायाः साधनं द्वयोः पदार्थयोः वर्तते। हंसरूप पदार्थेपि अस्ति, सरोरूपेपि पदार्थे वर्तते। एवं हंसरूपः यः पदार्थः तस्य श्री सारता संपादन रूपया क्रियया, सौंदर्य वर्धन रूपया क्रियया सरोवरान् प्रति
सरांसि प्रति कारणता वर्तते। एवं सरसाम श्री वर्धन द्वारा श्री सारता संपादन द्वारा हंसान प्रति कारणता वर्तते, जनकता वर्तते। एवं यत्र द्वौ पदार्थौ एकया क्रियया परस्परम उपकुर्वन्ति परस्परं प्रति कारणतां भजन्ति तत्र अन्योन्य नामकः अलङ्कारः भवति। द्वौ पदार्थौ यत्र परस्परम उपकुर्वन्ति क्रिया द्वारा परस्परम प्रति कारणतां व्रजतः। द्वौ पदार्थौ इति मया उक्तम्, अतः द्वौ पदार्थौ यत्र एकक्रियया परस्परं प्रति कारणे भवतः तत्र अन्योन्य नामकः अलङ्कारः भवति। तो हंसानां सरोभिः स्त्रीः अत्र वृत्तौ कथितम्, अत्र उभयेषामपि हंसानां सरसां च सरोवराणां तडागानां च परस्पर जनकता वर्तते। हंसानां सरांसि प्रति जनकता अस्ति, तर्हि साक्षात् जनकता नास्ति, यतो हि हंसरूपः पदार्थः स्वयं सिद्धः, सरोरूपः पदार्थः स्वयं सिद्धः, किंतु श्री सारता संपादन द्वारा हंसानां सरांसि प्रति जनकता अत्र वर्णिता, कारणता यत्र वर्णिता अस्ति। एवं सरसां हंसान प्रति श्री सारता संपादन द्वारेण सौंदर्य वर्धन द्वारेण जनकता वर्णिता अस्ति। एवं यत्र द्वयोः त्रयाणां विविधानां वा पदार्थानां क्रिया द्वारा परस्परं वर्ण्यमाना जनकता कारणता अन्योन्य नामकः अलङ्कारः उच्यते। वृत्तौ लिख्यते अत्र उभयेषामपि परस्पर जनकता मिथः श्री सारता संपादन द्वारेण अस्ति। एवं अन्योन्यालंकारः काव्य प्रकाशे विचारितः। अग्रिमः अलंकारः अस्ति उत्तर नामकः। उत्तर शब्दस्य अर्थः भवति प्रतिवचनम्। प्रतिवचनम् इति पर्यायः वर्तते। तत्र परिष्कृतः अर्थः वर्तते यस्य अर्थस्य ज्ञानेन प्रश्नस्य प्रतिबन्धः भवति। प्रश्नः उच्यते जिप्सा, ज्ञातुम इच्छा, जिज्ञासा। तो यस्य अर्थस्य ज्ञानेन जिज्ञासा पूर्णा भवति, जिज्ञासा प्रतिबद्धा भवति, सोऽर्थः उत्तरम उच्यते। तस्य वाचकं वाक्यमपि
बोधकः शब्दः अपि उत्तर शब्देन उच्यते। एवं प्रश्नः उच्यते ज्ञातुम इच्छा जिज्ञासा। तो जिज्ञासायाः उत्थापकं जिज्ञासायाः बोधकं वाक्यम् अपि प्रश्नः उच्यते। अतएव उत्तरपदार्थः रसगंगाधरे एवं परिष्कृतः। प्रश्न प्रतिबंधक ज्ञान विषयीभूतोऽर्थः उत्तरम। प्रश्नः यः वर्तते या जिज्ञासा वर्तते तस्य प्रतिबंधकं यत् भवति, अवरोधकं यत् भवति ज्ञानं, तस्य ज्ञानस्य विषयः यः अर्थः स उत्तरम उच्यते। एवं एकेन वाक्येन वक्तुं शक्यते यत् यस्य अर्थस्य ज्ञानेन प्रश्नकर्तुः जिज्ञासा पूर्णा भवति, शांता भवति, सोऽर्थः उत्तरं वर्तते। क्वचित् काव्ये किं भवति, उत्तरस्य प्रतिपादनं भवति, उत्तरवाक्यं भवति। तर्हि उत्तरवाक्य ज्ञानात् यत्र प्रश्नवाक्यस्य अनुमानं क्रियते तत्र उत्तरालंकारः भवति। तो अयं प्रथमः उत्तरालंकारः अस्ति। लक्षणं कृतम् उत्तरश्रुतिमात्रतः। उत्तरस्य अर्थात उत्तरबोधक वाक्यस्य या वर्तते श्रुतिः, श्रवणम् अथवा ज्ञानं तन्मात्रतः। मात्र शब्देन प्रश्नस्य व्यवच्छेदः वर्तते। अतः उत्तरवाक्यश्रवणेन, उत्तरवाक्यज्ञानेन यत्र प्रश्नस्य उन्नयनं क्रियते, प्रश्नस्य अनुमानं क्रियते, ज्ञानं क्रियते, स अलंकारः, सोऽलंकारः उत्तरम् उच्यते। उत्तरश्रवणेन प्रश्नस्य अनुमानं, प्रश्नस्य ज्ञानम् उत्तरालंकारः अस्ति। उन्नयनपदवाच्यम् एतत् ज्ञानं विषयतया अर्थनिष्ठं भवति। तस्मात् कारणात् उत्तरस्य अर्थालंकारता वर्तते। उत्तरालंकारः द्वितीयः कुत्र भवति तद्विषये उच्यते। तद्विषये उच्यते यत् यत्र प्रश्नः भवति एवं प्रश्ने सति तत्रापि उच्यते यत्र असकृत प्रश्ने सति। प्रश्नाः यत्र अनेक वारम् असकृत क्रियन्ते एवं असंभाव्यम् असंभवनीयम् उत्तरं यत्र दीयते तत्रापि उत्तरालंकारः भवति। अथवा तत्र प्रश्ने असकृत सति यत् असंभाव्यं वर्तते उत्तरं, तत् उत्तरम् एव उत्तरम् उच्यते, उत्तरालंकारः उच्यते। एवं उत्तरालंकारः द्विविधः भवति। उत्तरश्रवणेन प्रश्नस्य
अनुमानमपि उत्तरालंकारः एवं च असकृत प्रश्ने सति असंभाव्यम असंभावनीयम यत् उत्तरम भवति तदपि उत्तरालंकारः कथ्यते। द्वितीये उत्तरालंकारे असकृत इति पदं प्रयुक्तम्। तत्र सकृत प्रश्ने सति सकृत यद् उत्तरं दीयते तत्र उत्तरं यद् भवति तत् अलंकार रूपतां न प्राप्नोति, चमत्कारः न भवति। अतः प्रश्नाः असकृत भवेयुः एवं उत्तरम् अपि उत्तराणि अपि असंभाव्यानि उत्तराणि भवेयुः असकृत, तदैव चमत्कारः भवति इति असकृत इति कथनस्य तात्पर्यं वर्तते काव्यप्रकाशकारस्य एवं टीकाकाराः वर्णयन्ति। तत्र प्रथमं यद् उत्तरम् अस्ति तस्य उदाहरणं दीयते। पूर्वम् उच्यते प्रतिवचनोपलम्भादेव पूर्ववाक्यं यत्र कल्प्यते। यत्र प्रतिवचनस्य उत्तरस्य, प्रतिवचन शब्दस्य अर्थः अस्ति उत्तरं, तो प्रतिवचनस्य उत्तरस्य उपलम्भात् ज्ञानात् यत्र पूर्ववाक्यं प्रश्नभूतं पूर्ववाक्यं यत्र कल्प्यते तत् एकं तावत् उत्तरं भवति। उदाहरणं दीयते वाणी हत्थि दंता। एषा प्राकृत गाथा वर्तते। आनंदवर्धनस्य ध्वन्यालोके एषा गाथा लभ्यते। अत्र कश्चित् वणिक् अस्ति, स वाणिज्यं करोति, व्याघ्रचर्मणां वाणिज्यं करोति। अतः व्याघ्रचर्माणि एवं गजदन्तान् क्रेतुं स कस्यचित् व्याधस्य समीपे गच्छति, व्याधं प्रति गच्छति। कः? यः पुरुषः गजदन्तानाम् एवं व्याघ्रचर्मणां व्याघ्रकृतीनां वाणिज्यं करोति, व्यापारं करोति। स व्याधस्य समीपे गच्छति। स व्याधः वृद्धव्याधः वर्तते। स वृद्धव्याधः तं वणिजं प्रति कथयति कि हे वाणिजक, हे वणिक, हे वाणिज्यकर्ता, अस्माकं गृहे अस्मादृशां व्याधानां गृहे हस्तिदन्ताः, हस्तीनां दन्ताः, गजानां दन्ताः एवं व्याघ्रकृतयश्च व्याघ्रचर्माणि च कुतः भवेयुः, कुतः आगच्छेयुः। पूर्वं तु अस्माकं गृहे गजदन्ताः भवन्ति स्म। पूर्वं तु अस्माकं गृहे व्याघ्रचर्माणि भवन्ति स्म। किन्तु इदानीं गजदन्ताः व्याघ्रचर्माणि च न सन्ति। कुतः भविष्यन्ति?
तत्र कारणं वर्तते यावत् लुलितालकमुखी गृहे परिस्वक्कते सुनुषा, कि यावत् कालम अस्माकं गृहे सुनुषा या वर्तते पुत्रवधूः, सा पुत्रवधू परिस्वक्कते। परिस्वक्कनं नाम सविलासं गमनं चलनम्। अस्माकं गृहे वधूः यागता वर्तते, सा सविलासं हावभावं प्रदर्शयन्ती, हावभावान् प्रदर्शयन्ती भ्रमति। कीदृशी एषा अस्ति तो लुलितालकमुखी। अलकाः कुटिलकेशाः भवन्ति, तो लुलिताः सन्ति, चञ्चलाः सन्ति। अलकाः कुटिलकेशाः चूर्णकुन्तलाः यत्र यस्मिन्, तो एवं लुलितालकम, तो लुलितालकम वर्तते मुखम यस्याः सा लुलितालकमुखी। एवं बहुव्रीहि गर्भः, बहुव्रीहिः अत्र वर्तते। लुलिताः चञ्चलाः अलकाः कुटिलकेशाः यस्मिन् सन्ति, तत् लुलितालकम एतादृशं मुखम यस्याः वर्तते, अर्थात वधू या वर्तते, सा मम गृहे स्वकुटिलान् अलकान् मुखे कृत्वा, चञ्चलान् कुटिलान् अलकान् कृत्वा सविलासं यावत् भ्रमति तावत् अस्माकं गृहे हस्तिदन्तानां व्याघ्रकृतीनां च संभावना नास्ति। पूर्वं मम पुत्रः बलवान् आसीत्, असौ व्याघ्रान् हन्ति स्म, गजान् हन्ति स्म। अतएव अस्माकं गृहे गजदन्ताः व्याघ्रचर्माणि च आसन्। अहं पूर्वं तुभ्यं व्याघ्रचर्माणि हस्तिदन्तान् च बहूनि दत्तवान्, किन्तु इदानीं नास्ति। इदानीं सुनुषा आगता, तस्याः प्रेमपाशे अयं बद्धः, अयं दुर्बलः जातः, अयं दुर्बलः मम पुत्रः इदानीं व्याघ्राणां गजानां च हनने समर्थः नास्ति इति अभिप्रायः वर्तते। एवं वृद्धः व्याधः स्वगृहम् आगतं हस्तिदन्तानां हस्तिदन्तानां व्याघ्रचर्मणां च क्रेतारं वणिजं प्रति एवं वदति। एतत् वाक्यम् उत्तरवाक्यं वर्तते। एवं उत्तरवाक्यश्रवणेन अत्र अस्माभिः अनुमानं कर्तुं शक्यते यत् अवश्यमेव पूर्वं वणिक् व्याघ्रं प्रति प्रश्नं कृतवान् भवेत्। अहं व्याघ्रकृतीनां हस्तिदन्तानां च क्रेता अस्मि, अर्थी अस्मि, याचकः अस्मि, त्वं तान् देहि इति वाक्यं पूर्वं कृतं भवेत्। अत्र वृत्तौ लिख्यते हस्तिदन्तव्याघ्रकृतीनाम् अहम् अर्थी अस्मि, अहं याचकः अस्मि। ताः हस्तिदन्तव्याघ्रकृतिः व्याघ्रचर्माणि मूल्येन प्रयच्छ, मूल्यं गृहीत्वा मां त्वं देहि, एतदधिकमूल्येन विक्रीय अहं
लाभम अर्जयिष्यामि इति क्रेतुः वचनम् अस्ति। तत् क्रेतुः वचनम् अत्र प्रतिपादितं नास्ति, किन्तु अमुना वाक्येन वाणिजकहस्तिदन्ताः कुतो स्माकं व्याघ्रकृतयश्च यावत् लुलितालकमुखी गृहे परिस्वक्कते स्नुषा इति यत् कथनं वर्तते, इति यत् उत्तरं वर्तते, तेन पूर्ववाक्यम् एतत् अनुमीयते। अत्र कश्चन सूक्ष्मः विचारः क्रियते टीकाकारैः। मम्मटः लिखति, पूर्वं कारिकायां लिखितवान् कि उत्तरस्य श्रवणेन यत्र प्रश्नस्य अनुमानं भवति, प्रश्नवाक्यस्य उन्नयनं भवति, तत्र उत्तरालङ्कारः भवति। किन्तु स्वयं अत्र वृत्तौ लिखति कि क्रेतुः वचनं वर्तते, क्रेतुः वाक्यम् अस्ति, अहं हस्तिदन्तानां व्याघ्रकृतीनां च अर्थी अस्मि, याचकः अस्मि, क्रेता अस्मि, ताः मूल्येन प्रयच्छ। एतत् यत् वाक्यं वर्तते तद् वाक्यं तु प्रश्नरूपं नास्ति। अतः प्रश्नरूपत्वाभावेन कथम अत्र उत्तरालङ्कारः संगच्छते, यतो हि उत्तरस्य श्रवणेन यत्र प्रश्नवाक्यस्य अनुमानं तत्रैव उत्तरालङ्कारः कारिकया कथितः। वृत्तौ तु लिख्यते प्रतिलम्भो प्रतिवचनोपलम्भादेव पूर्ववाक्यं यत्र कल्प्यते। अत्र वृत्तौ वर्तते पूर्ववाक्यं, तो पूर्ववाक्यं प्रश्नरूपम् अपि भवितुम् अर्हति, अन्यथापि भवितुम् अर्हति। तो अयं पूर्ववाक्यम् इति यदि गृह्यते कि यत्र उत्तरस्य श्रवणेन कस्यचिद् अन्यस्य पूर्ववाक्यम् अनुमीयते, तत्र उत्तरालङ्कारः भवति, तर्हि तु अत्र दोषः नास्ति, यतो हि व्याघ्रकृतीनां हस्तिदन्तानां च अहम् अर्थी अस्मि, ताः मूल्येन त्वं देहि इति क्रेतुः वचनं प्रतीयते। क्रेतुः वचनं प्रश्नरूपं भवतु अथवा न भवतु। अतः वृत्ति ग्रंथ विलोकनात् प्रतीयते यत् कारिकायां प्रश्नस्योन्नयनम् इत्यत्र प्रश्नपदं यत् वर्तते, तत् प्रश्नपदं पूर्ववाक्यस्य उपलक्षणं वर्तते। तर्हि एवं लक्षणं फलितं भवति, उत्तरस्य श्रवणेन यत्र पूर्ववाक्यस्य अनुमानं भवति, तत्र उत्तरालङ्कारः स्यात्। तत् पूर्ववाक्यं प्रश्नरूपं भवतु अथवा अन्यथा भवतु। यतो हि वृत्तौ पूर्ववाक्यम् इति लिखितं, वृत्तौ च प्रश्नशब्दः उक्तः, तर्हि पूर्ववाक्यस्य अनुमानं भवेत्। तद्वाक्यं प्रश्नरूपम् अपि भवितुम् अर्हति, एवं च अन्यथा भी भवितुम् अर्हति। अतः हस्तिदन्त व्याघ्रकृतीनाम् अहम् अर्थी, ताः मूल्येन प्रयच्छ इति क्रेतुः वचनम् अत्र अनुमीयते, अमुना वाक्येन सम्यक् उन्नीयते। अतः अत्र उत्तरालङ्कारः अस्ति। तत्र प्रदीप व्याख्यायाम् अत्र प्रश्नवाक्यम् एव कल्पितम्, यतो हि वणिक्यः वर्तते, स उक्तवान् भवेत्, अहम् हस्तिदन्त व्याघ्रकृतीनां
क्रेतायस्मि किम तव गृहे गजदंत व्याघ्रचर्माणि सन्ति इति प्रश्नं स कृतवान्। अतः तस्य उत्तरं दीयते कि कुतः अस्माकं व्याघ्रकृतयः कृतयः हस्तिदन्ताश्च। तर्हि प्रश्नवाक्यं कल्पनीयम्। एवं च हस्तिदन्तानां व्याघ्रकृतीनाम् अहम् अर्थी अत्र प्रश्नवाक्ये एव यदि आग्रहः तर्हि अत्र भावार्थः मम्मटेन लिखितः इति बोद्धुं शक्यते। अत्रापि प्रश्नवाक्यं कल्पनीयम्। वणिक् व्याधं प्रति उक्तवान् तव गृहे किं हस्तिदन्ताः गजचर्माणि च सन्ति। तो एतत् प्रश्नवाक्यस्य अत्र उन्नयनं भवति। वृत्तौ पूर्ववाक्यं लिखितम्, अतः प्रश्नरूपता नहि अपि यत्र भवेत्, किन्तु मूलरूपेण यत्र प्रश्नः भवेत् तत्रापि उत्तरालङ्कारः भवेत् इति मम्मटस्य अभिप्रायः प्रतिभाति। एवं उत्तरवाक्यश्रवणेन प्रश्नस्य प्रश्नभूतस्य पूर्ववाक्यस्य उन्नयनम् अनुमानं प्रथमः उत्तरालङ्कारः वर्तते। अत्र शंका जायते यत् अत्र काव्यलिङ्गम् अलङ्कारः कथं न भवेत्। यतोहि उत्तरस्य ज्ञानम् उत्तरवाक्यस्य ज्ञानं कारणम् अस्ति। कस्य? प्रश्नवाक्यज्ञानस्य कारणं वर्तते। अतः अत्र काव्यलिङ्गालङ्कारः भवतु तर्हि काव्यलिङ्गात् उत्तरालङ्कारस्य भेदः अत्र प्रतिपाद्यते कि न च एतत् काव्यलिङ्गम्, एतत् उत्तरं काव्यलिङ्गं नास्ति। यतोहि काव्यलिङ्गे यः हेतुः भवति, यः हेतुभूतः पदार्थः भवति, स जनकः भवति। तो जनक रूपेण यः पदार्थः स पदार्थः तत्र काव्यलिङ्गेन उच्यते। तो कार्यकारणयोः तादरूप्यं स्वीक्रियते। यथा मृत्तिकायाः कार्यं भवति घटः, अतः तत्र तादरूप्यं भवति, तद्रूपता भवति। घटेपि मृदरूपता भवति। तो तादृप्यपदेन अत्र जन्यजनक भावरूपः यः सम्बन्धः वर्तते, कार्यकारणभावः यः वर्तते, तस्य ग्रहणम्। तो अत्र उत्तरवाक्यं यत् वर्तते तत् उत्तरवाक्यं प्रश्नवाक्यस्य जनकं नास्ति। यतोहि प्रश्नवाक्यम् एव उत्तरवाक्यस्य जनकं भवति। प्रश्नवाक्यं श्रुत्वा एव कश्चित् उत्तरं प्रयच्छति, उत्तरं ददाति। तो न च एतत् काव्यलिङ्गम् उत्तरस्य तादृप्यानुपपत्तेः। उत्तरं यत् वर्तते तत् कारकहेतु नास्ति, जनकं नास्ति प्रश्नवाक्यस्य। अतः काव्यलिङ्गं नास्ति। काव्यलिङ्गे कश्चित् पदार्थः, कश्चित् वाक्यार्थः कस्यचित् पदार्थस्य कस्यचित् वाक्यार्थस्य वा जनकः भवति, कारकः भवति। न हि प्रश्नस्य प्रतिवचनं जनको हेतुः। जनकः हेतुः नास्ति अयं प्रश्नस्य प्रतिवचनम्। उत्तरं यत् वर्तते तत् प्रश्नस्य जनको हेतुः नास्ति।
अतः काव्यलिंगालंकारे अस्य अंतर्भावस्य संभावना नास्ति, अत्र काव्यलिंगम इति वक्तुं न शक्यते। एवं तर्हि अनुमानं भवतु, ज्ञापकं कारणं यत्र भवति तत्र अनुमानं भवति। यथा धूमज्ञानेन वह्नेः अनुमानं भवति, तथैव उत्तरवाक्यज्ञानेन प्रश्नवाक्यस्य अनुमानं भवति। तर्हि अनुमानालंकारः अत्र स्वीकरणीयः। तर्हि उच्यते न अपि इदम् उत्तरम् अनुमानम् अस्ति। तत्र कारणं दीयते साध्य साधनयोः अनिर्देशात्। यत्र साध्यस्य साधनस्य च निर्देशः भवति तत्रैव अनुमानालंकारः भवति। यथा पूर्वं यत्रैताः लहरी चराचल दृशः इत्यादि उदाहरणं दत्तं, तत्र साध्यस्यापि निर्देशः अस्ति, साधनस्यापि निर्देशः अस्ति। अत्र तु केवलं साधनस्य निर्देशः वर्तते, उत्तरस्यैव निर्देशः। उत्तरं यत् उत्तरं यस्य ज्ञानं प्रश्न ज्ञानस्य कारणं भवति तस्य एव केवलम् अस्ति निर्देशः। तो साध्य साधनयोः अनिर्देशात् अत्र साध्यस्य साधनस्य च निर्देशः नास्ति। एवं एकधर्मिनिष्ठतया इदम् अनुमानम् अस्ति इति वक्तुं न शक्यते। काव्य प्रकाशस्य एषा या पंक्तिः वर्तते तत्र द्विधा व्याख्यानं लभ्यते। तो एकं व्याख्यानं वदति यत् एकस्मिन्नेव धर्मिणि अर्थात एकस्मिन्नेव पक्षे यत्र साध्यस्य साधनस्य च निर्देशः भवति तत्रैव अनुमानालंकारः भवति। यथा तर्कवाक्यं प्रसिद्धं वर्तते पर्वत रूपे पक्षे एव परार्थानुमाने साध्यस्य वह्नेः अपि निर्देशः भवति, एवं च साधनस्य धूमस्यापि निर्देशः तत्र भवति पर्वतो वह्निमान् धूमात्। तो एक धर्मिनिष्ठत्वेन एक धर्मिनिष्ठतया एक पक्ष वृत्तितया एकस्मिन् पक्षे साध्य साधनयोः वृत्तितया यत्र निर्देशः तत्र अनुमानं भवति। अत्र तु उत्तरं यत् वर्तते तो उत्तरवाक्यम् अस्ति व्याधस्य वाक्यं वर्तते और अनुमीयमानं यत् वर्तते प्रश्नवाक्यं यत् वर्तते तो प्रश्नवाक्यं यत् साध्यभूतं वर्तते तत्तु व्याघ्रचर्म क्रेतुः वर्तते, वणिजः वाक्यं वर्तते। एवं साध्यं यत् अस्ति प्रश्नवाक्यं या प्रश्नः यः वर्तते स प्रश्नः वर्तते प्रष्टरी व्याधे वर्तते, वणिजी वर्तते। वणिक् प्रश्नं करोति यतः प्रश्नः वणिजी वर्तते। किन्तु उत्तरं यदस्ति तत् उत्तरं तु संबद्धं वर्तते व्याधेन संबद्धं वर्तते। एवं साध्य साधनयोः अत्र वैयधिकरण्यं वर्तते। एक धर्मी निष्ठत्वं नास्ति। तो एक धर्मी निष्ठत्वेन यदि प्रश्नस्य एवं च प्रश्न रूपस्य साध्यस्य एवं उत्तर रूपस्य साधनस्य च यदि निर्देशः भवेत् तदा तु अलंकारः यत्र मंतुं शक्यते।
तो एक धर्मी निष्ठतया साध्य साधनयोः अनिर्देशात् न अपि इदम् अनुमानम् अनुमानालंकारः यत्र नास्ति। अन्ये टीकाकाराः वदन्ति प्रश्नस्य अनुमानम् एव अत्र अभीष्टम्। उत्तरवाक्येन प्रश्नस्य अनुमानम् अभीष्टम् अस्ति। यतोहि समुन्नयनम् उन्नयन इति शब्दस्य अर्थः यह वर्तते स अनुमानम् एव अर्थः कृतः वर्तते। तर्हि यत्र एवं वक्तव्यं व्याधवाक्यं यदस्ति तो व्याधवाक्यं प्रश्नवत् व्याधवाक्यम् एव वर्तते पक्षः। तो व्याधवाक्यं प्रश्नवत् व्याधवाक्ये प्रश्नस्य अनुमानं भवति। कथम उत्तरत्वात् कि उत्तरवाक्यं यत् भवति तत् प्रश्नवत् भवति। प्रश्नपूर्वकत्वं तत्र भवत्येव। प्रश्नपूर्वकत्वं विना वाक्ये उत्तरत्वम् एव न संभवति। अतः व्याधवाक्यम् अत्र वर्तते धर्मी पक्षः। तस्मिन् प्रश्नस्य अनुमानं क्रियते। प्रश्नवत्वम् अत्र वर्तते। व्याधवाक्ये प्रश्नपूर्वकत्वम् अस्ति साध्यम् और तत्र हेतुः उत्तरत्वं दीयते। तर्हि प्रश्नवत्वम् उत्तरत्वं च एकस्मिन्नेव व्याधवाक्ये वर्तते। अतः एकधर्मिष्ठत्वेन अत्र साध्यसाधनयोः सत्ता अस्ति। अतः अनुमानं क्रियते। प्रश्नः अनुमीयते किन्तु अत्र प्रश्नस्य साक्षात् निर्देशः नास्ति। प्रश्नवाक्यस्य यदि साक्षात् निर्देशः भवेत् तदा तु अनुमानालंकारः वक्तुं शक्यते। प्रश्नस्य अनुमीयमानता भवतु नाम किंतु प्रश्नस्य कविना निर्देशः न कृतः। प्रश्नवाक्यस्य निर्देशः न कृतः। प्रश्नवाक्यं यत् वर्तते तो प्रश्नवत्वम् अस्मिन् उत्तरवाक्ये अनुमानगम्यम् अस्ति। अनुमानालंकारे तु तत्र साध्यं यत् भवति तत् अनुमानेन बोध्यं न भवति। तत्र हि पक्षे द्वयोः शब्देन प्रतिपादनं भवति। तस्मात् कारणात् अत्र अनुमानालंकारः नास्ति। अतः साध्यसाधनयोः अनिर्देशात् इति अलंकारान्तरम् एव उत्तरं साधीयः। अन्यः एव अलंकारः वर्तते। अयम् उत्तरालंकारः प्रथमः यः उत्तरालंकारः स अन्यः एव। उत्तरं प्रश्नस्य जनकं हेतुः नास्ति। अतः काव्यलिंगं न वर्तते। अत्र प्रश्नस्य निर्देशः एव नास्ति। साध्यस्य निर्देशः एव नास्ति। प्रश्नः यः वर्तते साध्यः प्रश्नवाक्यं यत् साध्यं तत्तु व्याधवाक्ये अनुमीयते न तु प्रश्नरूपस्य साध्यस्य निर्देशः। अतः अनुमानालंकारः अपि स्वीकर्तुं न शक्यते। अनुमानालंकारस्तु तत्र स्वीक्रियते यत्र द्वयोः साध्यसाधनयोः निर्देशः यथा यत्र इताः लहरी चराचलदृशः इत्यादौ प्रतिपादितं पूर्वम् अस्ति। एवं प्रथमः उत्तरालंकारः उदाहृतः। अग्रे वर्तते द्वितीयः उत्तरालंकारः। तस्य विषये उच्यते प्रश्नात् अनन्तरं। यत्र प्रश्नः
शब्देन प्रतिपादितः भवति तत्र प्रश्नातनन्तरं लोकातिक्रान्तगोचरतया यत् असंभाव्य रूपं प्रतिवचनं स्यात् तत् अपरम उत्तरम, कि प्रश्नात् अनंतरम यत् उत्तरम दीयते तत् उत्तरम लोकोत्तरम भवेत्, लोक प्रसिद्धम न भवेत्, लोके असंभाव्य रूपम भवेत्, तदा तत् प्रतिवचनम एव उत्तरालंकारः भवति। अनयोश्च मने अनयोः प्रश्नोत्तरयोः सकृत उपादाने न चारुता प्रतीतिः, अतः असकृत इति उक्तम्। तर्हि एवं लक्षणं पर्यवसन्नं भवति। असकृत प्रश्ने सति असंभाव्यम उत्तरम द्वितीयः उत्तरालंकारः भवति। उदाहरणं प्राकृत गाथा एव दीयते, का विषमा दिव्यगई इत्यादि। का विषमा दैवगति, किम लब्धव्यम यत् जनो गुणग्राही, किम सौख्यम सुकलत्रम, किम दुःखम यत् खलो लोकः। अत्र प्रश्नः कृतः कि विषमा गतिः का विषमा वर्तते, तर्हि उत्तरं दीयते दैवगतिः। दैवस्य गतिः, दैवस्य आचरणं विषमं वर्तते, दुर्ज्ञेयं वर्तते, दैवगतिः दुर्ज्ञेया वर्तते। एवं किं लब्धव्यं, कः लब्धव्यः भवति, किं वस्तु ग्रहणीयं भवति, तर्हि कथ्यते यः जनः गुणान् गृह्णाति स गुणग्राही जनः एव लब्धव्यः प्रापणीयः। सौख्यम किं वर्तते, सुखम किं वर्तते, तर्हि सुकलत्रम, शोभनं कलत्रम, सुभार्या या वर्तते सा एव सुखम वर्तते। एवं दुःखम किम अस्ति, तर्हि खलो लोकः, यः खलः लोकः भवति, दुष्टः लोकः स दुष्टः। अत्र दुष्टः लोकः एव दुःखं वर्तते। एवं अत्र अनेके प्रश्नाः सन्ति। एवं च अनेकेषां प्रश्नानाम् उत्तरं यत् दत्तं तत् अनेकम् उत्तरं वर्तते, तत् उत्तरम् असंभाव्यं वर्तते। कथं यत् दैवगतिः या वर्तते तस्याः दैवगतेः विषमता वर्तते, तो तस्याः विषमता या वर्तते स लोके प्रसिद्धं नास्ति, कि दैवगतिः सर्वत्र विषमा एव भवति इति नास्ति। एवं दैवगतेः वैषम्यं लोका प्रसिद्धं वर्तते, लोके असंभाव्यं वर्तते, अर्थात लोके अप्रसिद्धं वर्तते। एवं गुणग्राही जनः ग्राह्यः, तो गुणग्राहिणः जनस्य या ग्राह्यता वर्तते सा ग्राह्यता लोक प्रसिद्धा नास्ति। यदि लोके तस्याः एव प्रसिद्धिः स्यात् तदा सर्वे गुणग्राहिणः एव जनान् प्राप्नुयुः। एवं च सुकलत्रं यत् वर्तते तत् सुखं नास्ति, अपितु सुखस्य कारणं वर्तते। एवं खलः दुःखं नास्ति, खले दुःखस्य कारणत्वं वर्तते लोके। अतः खलस्य दुःख कारणत्वं सुख कारणत्वं च सुकलत्रस्य लोके प्रसिद्धं नास्ति। अतः एव टीकाकाराः लिखन्ति दैवगत्यादेः वैषम्यादि लोका प्रसिद्धम् एव प्रतिपाद्यते। अतः अत्र द्वितीयः उत्तरालंकारः वर्तते। अत्र
प्रश्नः भवति परिसंख्या अलङ्कारः यः भवति तत्रापि क्रियते कि किं भूषणं सुदृढं किं वर्तते तर्हि उत्तरं दीयते यशः न रत्नं। तो तत्रापि उदाहरणे दृष्टं यत् असकृत प्रश्नाः सन्ति एवं असकृत उत्तराणि सन्ति, तर्हि प्रश्नरूपा या परिसंख्या वर्तते, प्रश्नपूर्विका या वर्तते परिसंख्या नामकः प्रश्नपूर्वकः यः अलङ्कारः, तत्र अस्य द्वितीयस्य उत्तरस्य अन्तर्भावः कथं न भवेत्? तर्हि उच्यते अत्र प्रश्नपरिसंख्यायाम् अन्यस्य निषेधे एव तात्पर्यं कवेः भवति। मुख्य तात्पर्य विषयता निषेधे अस्ति, अर्थात रत्ने भूषणत्वस्य निषेधे एव तात्पर्यं भवति। तो प्रश्न परिसंख्यायाम् अन्यस्य व्यपोहे निषेधे एव तात्पर्यं भवति। अत्र तु अत्रैव तात्पर्यं वर्तते कि देवगतौ विषमत्वं यत् वर्तते तो विषमत्वम् एव अत्र साध्यते तात्पर्य विषयतया यत्र बोध्यते। गुणग्राहिणी जने एव लब्धव्यत्वम् अत्र उच्यते। एवं सुकलत्रे सुखत्वं खले च दुःखत्वं यत्र प्रतिपाद्यते। अतः यत्र वाच्ये एव विश्रान्तिः भवति, श्रोतुः संविदः ज्ञानस्य विश्रान्तिः आकाङ्क्षायाः शान्तिः वा वाच्ये एव भवति। किन्तु परिसंख्यायां यः निषिध्यमानः अर्थः तो निषेधे एव मुख्यं तात्पर्यं भवति। तो यह तु वाच्ये एव विश्रान्ति इति अनयोः विवेकः। प्रश्न परिसंख्यायाः एवं च द्वितीयस्य उत्तरस्य अयमेव विवेकः वर्तते। इत्थं उत्तरालङ्कारः द्विविधः भवति। उत्तरश्रवणेन पूर्ववाक्यस्य प्रश्नस्य अनुमानम् एवं च असकृत प्रश्ने सति असंभाव्यम् असकृत उत्तरं यत्र निबध्यते तत्रापि उत्तरालंकारः, किन्तु स द्वितीयः उत्तरालंकारः भवति। टीकाकाराः असकृत इति पदम् उपलक्षणपरतया व्याख्यान्ति, कथयन्ति यत्र एकः एव प्रश्नः एकमेव उत्तरं भवेत्, यदि तत्र कश्चन व्यङ्ग्यार्थः प्रतीयमानः अर्थः प्रतीयते, चमत्कारः प्रतीयते, तदा एकस्मिन् प्रश्ने सति एकस्मिन् उत्तरे सत्यपि द्वितीयः उत्तरालङ्कारः स्वीकर्तुं शक्यते। तत्र उदाहरणं दत्तं वर्तते कि कश्चित् काञ्चित् नायिकां पृच्छति, किमिति कृशासि कृशोदरी, हे कृशोदरी त्वं विरहिणी असि, कृशात् त्वं दुर्बला, कस्मात् कारणात् असि। तदा उत्तरं दीयते नायिकया, किं तव परकीय वृत्तान्तः, परकीयाया वर्तते नारी, तस्याः वृत्तान्तः तव किं प्रयोजनं, परदार विषये चिन्तनेन तव को लाभः। अत्र प्रश्नस्य अभिप्रायः वर्तते कृशोदरी त्वं कृशासि अर्थात् विरहिणी असि, अहं तव विरह दुःखं दूरीकर्तुं समर्थः अस्मि, मयि सामर्थ्यं वर्तते तव काम संतापं दूरीकर्तुम्। अतः यत्र किमिति कृशासि कृशोदरी इति कथनेन वक्तरि प्रश्नकर्तरि अत्र सामर्थ्यं प्रतिकार सामर्थ्यं विरह प्रतिकार सामर्थ्यं यत्र गम्यते। और परकीय वृत्तान्तः किम इति उत्तरेण
अत्र तस्याम नायिकायाम पातिव्रत्यम गम्यते कि अहम परदारा अस्मि, अतः मद विषये त्वया चर्चा न कर्तव्या। तेवं एकस्मिन् प्रश्ने एकस्मिन्नेव उत्तरे च यत्र भवति चमत्कारः प्रतीयमानता तत्रापि अयम् अलङ्कारः स्वीकर्तुं शक्यते। एवं क्वचित् प्रश्नवाक्यम् एव उत्तरवाक्यं भवति, यथा प्रसिद्धं वर्तते के दारपोषणरताः इति प्रश्नः। दारपोषणरताः के सन्ति? तर्हि उत्तरम् एव तदेव भवति, के दारपोषणरताः, ये केदाराणां क्षेत्राणां पोषणे रताः सन्ति। का शीतलवाहिनी गंगा वर्तते? तर्हि तदेव उत्तरं भवति, का शीतलवाहिनी गंगा शीतला अस्ति। कंसं जघान कृष्णः, तर्हि कंसमेव जघान कृष्णः इति भवति, कंबलवन्तं न बाधते शीतम् इत्यादि। तो तत्रापि प्रश्नवाक्यस्यैव यत्र उत्तरवाक्यत्वेन परिणामः तत्रापि अयमेव अलङ्कारः स्वीक्रियते। एवं उत्तरालङ्कारस्य विषये मम्मटस्य यत् मतं तत् अत्र प्रतिपादितम्। इत्थम् अद्य अलङ्कारद्वयम् उक्तं। तत्र अन्योन्यालङ्कारः, अन्योन्यालङ्कारः भवति द्वयोः सिद्धयोः पदार्थयोः एकया क्रियया परस्परस्य जननम्, परस्परं प्रति कारणता अन्योन्यालङ्कारः भवति। एवं उत्तरवाक्यश्रवणात् प्रश्नवाक्यस्य पूर्ववाक्यस्य उन्नयनम् अनुमानं प्रथमः उत्तरालङ्कारः। एवं च प्रश्ने असकृत सति असंभाव्यं यत् वर्तते उत्तरं तदपि उत्तरं भवति इति उत्तरालङ्कारस्य द्वैविध्यम् अस्ति। एवं अद्य अलङ्कारद्वयं यथामति विचारितम्।